सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनादिभवे भवसुमं भवोद्भवाय नमः ॐ वामदेवाय नमो ज्येष्ठाय नमो श्रेष्ठाय नमो रुद्राय नमो कालाय नमो कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमः बलप्रमथनाय नमः सर्वभूततमनाय नमो मनोन्मनाय नमः ॐ अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यः नमस्ते अस्तररुद्ररूपेभ्यः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ ईशानः सर्वविद्यानाम् ईश्वरं सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो अस्तु मे सदा शिवो।